नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरिञ्चि नारायण शङ्करात्मने ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यां सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेशा तेजस्विरश्मिभावना एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्म च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो दनदः कालो यमः सोमह्यापां पतिः पितरो वसवः साध्या ह्यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकर आदित्य सविता सूर्यखगः पूषा गभस्तिमान् सुवर्णसदृशो भानुहिरण्यरेता दिवाकर हरिदस्व सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुत्वष्टा मार्ताण्डकोसुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनादस्तमो वेदी ऋग्यजुषामपारगः घनावृष्टिरपां मित्रः विन्ध्यवीधिप्लवङ्गमः आतपी मण्डली मृत्यु पिङ्गळ सर्वतापनः कविर्वो स्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मनमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यास्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यावर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोज्ञाय हिमज्ञाय शत्रुज्ञाय मितात्मने कृतज्ञाज्ञाय देवाय ज्योतिषां पतये नमः तप्तचामिकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे
नासायत्येष वै भूतां तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रीणां वेदाश्च क्रतवैश्च क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजायस्वैनामेकाग्रह देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वां वदिष्यसि एवमुक्ता तदागस्त्यो जगाम च यदा गतम् एतच्छ्रुत्वा महातेजा नष्टाशोको भवत्तदा धारायामास सुप्रीता राघवा प्रयतात्मावान् आदित्यं प्रेक्षा जप्त्वा तु परं हर्षमवाप्तवान् त्रिराक्षम्या शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वदेतस्य धृतोऽभवत् आधा रविरवदनीरीक्ष्या रामं मुदितमुनाः परमं प्रहृष्यमानः निशीचरपतिसंशयं विदित्वा सुरगणमध्य गतो वाचस्वरेति इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे पञ्चाधिकशततमः सर्गः। जय सूर्यनारायण देव्यै नमः।